सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णकाय नमः ओं कपिल ओं विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः सूर्पकर्णाय नमः ओं हेरम्बाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः श्री बालगजानन देवताभ्यो नमः श्री लक्ष्मी गणपति देवताभ्यो नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलां श्रीं श्रीमात्रे नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं ऐं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलं ह्रीं क्लीं सकलरीं सौः सकलां ह्रीं श्रीं श्रीमाता श्री महाराज्ञी श्रीमत् सिंहासनेश्वरी शतकनुगुण संबोधा देवकार समुचिता ओं श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलं ह्रीं क्लीं सकलरीं सौः सकला ह्रीं श्रीं उच्चत्वानु सहस्राभाजितुर्बाहु समर्था करागस्वरूपासाढ्याकुर्ता कराङ्गसोत्सरा ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं क्लीं सकलरीं सौः सकला ह्रीं श्रीं मनोरमेशोदन्नापञ्चतन्मात्रसाय कालिचारण प्रभापुरा मज्जत् ब्रह्माण्डमण्डला ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलां श्रीं चम्पकाशोकुन्नाकाशोकुन्दिरतिजाकुरिन्द्रणस्त्रिणैकनत्कोटिर्मणिता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलं ह्रीं क्लीं सकलरीं सौः सकलां ह्रीं श्रीं अभीष्टाष्टमी चन्द्रविभ्राजातिलकस्तरशोभिता लोकचन्द्रालङ्काभामृणाविशेषिका ओं श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलं ह्रीं क्लीं सकलरीं सौः सकलां ह्रीं श्रीं मधुरस्फुरमङ्गल्या गृहोत्करुणजलिकावक्त्रलक्ष्मी परिवाह चरणमीलामलोचना ओं श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलां ह्रीं श्रीं नवचमपुष्पभारासातनुराजधातारा कान्तिरस्कारे नासा आभरणभासुरा ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलां ह्रीं श्रीं गदं जिरिकृता कर्मोन्मनोहराताणिपुतानप्रोणपण्डिता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलां ह्रीं श्रीं मत्पराधरादृशापरिभावोहनोत्रमश्रीकार ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलां ह्रीं श्रीं सुतविद्याङ्कुराकारादियं देवतला कर्पूरविघामोदा समाकर्षणदिगन्तरा ओं श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलां ह्रीं श्रीं नित्यसल्लाभमाधुर्या विनिर्विचित गच्छिवे मन्दस्मृतप्रभापुरा वच्चित्कामे समानसा ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलां ह्रीं श्रीं मनाकलसदृशाचुभगस्त्रिविराजधागभयसबद्धमङ्गल्या श्रोत्रशोभितगन्धरा ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं वायुपुत्राय ओं रामकार्यधुरन्धराय मम अभीष्टं प्रयच्छस्व ओं ऐं कैलरीं
क्लीं सकलडिं सौः सकलडिं त्रिङ्गनकाङ्गदकेयूराकमनी उजानुदा रत्नाग्रवे चन्द्रा कलोला मुक्ता फलानुदा ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं वाय श्रीं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलां श्रीं कमेश्वर प्रमणत्वणे प्रथमनस्तनीनाभ्यालबालरोमाले लताबलकुचित्वै ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं लक्ष्मणोलताधारातासां नैविच्यमा सर्वानन्दमुच्चा पट्टुवन्तफलत्री ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं अरुणोर्णवस्तुमावस्त्रवास्मृतिगणितडीरत्रिगणगानं ज्ञानसनाथमूर्छिता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्रायाभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं कमेश्वर सौभाग्यमर्त्वोर्दयनदा माणिक्यमुकुटाकाराज्ञानदैवराजिता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीमेन्द्रगोपरिक्षिप्ता स्मरतुडाभिजिह्वा गूढगुल्भा कूर्मश्चेष्टप्रधानता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं नकदिनासमुज्जनतमुगुणापतदेवर्वासाला पराकृतस्वरूपः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं सिञ्जानमणिमिज्जरामणित श्रीपदाम्बुजा माराणिमधगमनामहालामक्षपति ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं ओं श्रीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं सर्व अरुणानवच्चाङ्गी सर्व आभरणभूषिता शिवकामेश्वराङ्गस्था शिवा स्वाधीनलभा ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं सुवीरगमचिस्ता श्रीमन्नगरनायिका चिन्तामणि पुरान्तस्तामञ्जपरमासनसुधा ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं ओं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं महापद्माणिसंस्थागतमर्वासिनी सुधासकरमचिस्ता कामाक्षी कामकायिनी ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्ध्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलां ह्रीं श्रीं देवऋषिगणसङ्घाता श्रीमानात्मैवामन्नासुरदिक्ताशक्तिसेना समनुता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं सम्पत्करी समारूढा सुन्दरवडसेविता स्वारूढा दष्टादशकोटिपुरावृता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीं चक्रराजधारुणा सर्वायुधभटकदा केचक्रधारुणा मन्त्रिणी प्रसीविता ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलां ह्रीं श्रीं गिरिचक्रधारुणा दण्डादवृक्षदा ज्वालामल्लिकाकृतां गिरिकारवच्चिका ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि समुद्राय मम अभीष्टमे प्रयुज्य स्वा ओं ऐं ऐलरीं क्लीं सकलडिं सौः सकलडिं श्रीमणसंयुक्तविक्रमक्षदानित्यापराक्रमाटोपा निरीक्षणसमुच्चका ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदाश्रीं ह्रीं श्रीं महालक्ष्मी
नमो नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलानिं श्रीमण्डवत्रोदिक्तबालामकृणन्तामन्त्रिणिमाविष्यता ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओम श्रीं ह्रीं क्लीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं शुक्रवर्णहरणावाराहि वीर्यनन्दा कामेश्वरं कालोकाकलिप्त श्रीगणेश्वर ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओम श्रीं ह्रीं क्लीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं महागणेशमुण्डाग्नित्रपरिचिता मण्डासुरेन्द्रणिर्मुक्ता शस्त्रभर्चस्त्रवर्चिने ओम श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं कराङ्गुलीनकुत्पन्ना नारायणसाकृतिः महापाशुपदास्त्राग्ने निर्दिग्धास्तुसैनिका ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं वायुपुत्राय श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं कमेश्वरदिक्तासमुण्डासुरजनिका प्रभोपेन्द्रमहेन्द्रादि देवसोस्मि ओम श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय मम सर्वभीष्टमे स्त्रे मम भीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं हरणेत्राणसन्दिग्धाकमसञ्जीवनुचिते श्रीमद्भागवतकूटेकास्वरूपं भजा ओम श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं ओम श्रीं ह्रीं क्लीं ओम श्रीं ह्रीं क्लीं ओम श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं कण्ठादहागणितामच्चूडुसुरुणे शक्तिगुणेकदापन्नागच्छतो भगदान्ने ओम श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं मूलमन्त्रात्मका मूलप्रतिनिधिदेवरा कुलामृतगिरिस्काकुलसङ्केतभागणे ओम श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय मम अभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी कुलासंयान्तस्था संचाचारतत्र ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं मूलाधारैकरणया ब्रह्मगणतिभेदिनीमणिपुरान्तरुद्धा विष्णुगणतिभेदिनी ओम श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं आज्ञाचक्रान्तरणस्था रुद्रग्रन्थिभेदिनी सहस्रारामझारुणा सदा सरावर्णे ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं तटिलदासमरचिचक्रोणसंस्था महाशक्तिः कुण्डलीं स्वतन्त्रैः से ओम श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं भवानी भावनागम्या भवानी जुटारिकापुत्रप्रियापुत्रमूर्ति भक्तसौभाग्यदायिनी ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय मम सर्वाभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं भक्तिप्रियां भक्तिमयामः शाम्भवी शरधारजा सर्वाणि सर्वदायिनी ओम श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं शङ्करी श्रीगिरिसद्वीसरचन्द्रभारणा सदोधरीसद्मदे निराधारा निरञ्जना ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ओम श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि धुरन्धराय ममभीष्टमे प्रयच्छस्व ओम ऐं ऐलरीं क्लीं सकलनं सौः सकलनं श्रीं निर्लेपानिर्मलानत्यानिराकारानिराकुलानिर्णानिष्पासन्ता निष्कामानिर्प्रभास्वा ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी
नमो नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं त्रीं नित्यमुक्ता निर्विकारा निष्प्रपञ्चारणा श्रिया नित्यशुद्धा नित्यबुद्धा निर्विचारणन्त्र ओम त्रीं त्रीं कमले कमलालये परसेद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं निष्कारणा निष्कलङ्का निर्पादरणीश्वरा निराकारागमद्री निर्मदावधना श्री ओम त्रीं त्रीं कमले कमलालये परसेद प्रसीदा त्रीं त्रीं ओम महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं त्रीं निश्चिन्ता निरहङ्कारा निर्मोहा मोहना श्री निर्ममा ममता श्री निष्प्रभा पवना श्री ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं निष्कुरुधा कुरोदशमने निर्लोभा लोभना श्री निस्संशयासंसिग्निर्भुवा भुवना श्री ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं निर्विकल्पा निराबाधा निर्भेदा वेदना श्री निर्नाशा मुच्यवदनी निष्क्रिया निष्परिग्रहा स्व ओम त्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्य धुरन्धराय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं निस्तुरानि शिखरानि निरपायाननित्यादुरपादुकमादुकादुकान्तरि सुखप्रदा ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं दुष्टदुराचारसमने दोषवच्चिदाश्रमज्ञानसंतृकटनासमान्नधिकवच्चिदा ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं सर्वशक्तिमयी सर्वमङ्गलासिद्धिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी ओम त्रीं त्रीं कमले कमलालये परसेद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं सर्वयन्त्रात्मका सर्वतन्त्रूपा मनोन्मने महेश्वरी महादेवी महालक्ष्मी वरुणप्रिया ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं महारूपा महाभुजा महापद्मनाशिनी महामाया महासत्त्वा महाशक्ति महारथी ओम त्रीं त्रीं कमले कमलालये परसेद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकारि सुरन्द्राय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धि महासिद्धि महायुगेश्वरेश्वरी ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रामकार्य धुरन्धराय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं महातन्त्र महामन्त्र महायन्त्र महासना महायक्र महारजा महावैरभूषिता ओम त्रीं त्रीं कमले कमलालये परसेद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रामकार्य धुरन्धराय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं महेश्वर महाकृपा महाकरुणसाक्षिणी महाकामेश्वरी महात्रिपुरसुन्दरी ओम त्रीं त्रीं कमले कमलालये परसेद प्रसीदा त्रीं त्रीं महालक्ष्मी नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकार्य धुरन्धराय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं चतुष्षष्टुभुजारजा चतुष्षष्टिकलामयी महाचतुष्षष्टिगणीकरसेविता ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी नमो नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकार्य धुरन्धराय मम भीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं मनोविद्याचन्द्रविद्याचन्द्ररूपाचारहासा चारुचन्द्रकलाधर ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी नमो नमः ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी नमो नमः ओम त्रीं क्लीं त्रीं ऐं ह्रीं वायुपुत्राय रमकार्य धुरन्धराय मम अभीष्टमे प्रयच्छस्व ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं त्रीं चराचर जगन्नाथा जगन्नाथरिगित्रा परदेवपुण्यः पद्मनाभसमप्रभा ओम त्रीं त्रीं कमले कमलालये प्रसीद प्रसीदा त्रीं त्रीं महालक्ष्मी
नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकरणीं सौः सकलरीं त्रीं पञ्चप्रदशनास्तिना पञ्चप्रमसुर्पणी श्रमयी परमानन्दा विज्ञानघनरूपिणी ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकरणीं सौः सकलरीं त्रीं ध्यानध्यात्रैर्वाद्रमात्रमूर्तिदा विश्वरूपा चकरणे स्वपन्ते दैसात्मका ओं श्रीं श्रीं कमले कमलालये प्रसीदा श्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं सुप्ता प्रज्ञात्मका तुर्या सर्वावस्था परिता सूस्यकर्त्रे ब्रह्मरूपा गुप्त्रे गोविन्दरूपिणी ओं श्रीं ह्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं संहारिणी रुद्रपातिरोधरकरेश्वरी सदा शिवानुकृता पञ्चभुजपरायणा स्वाहा ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं मौनमण्डलमध्यस्था भैरवीकुमारदेवद्वासरामुदे पद्मनाभ सहोदरी ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं उन्मेषुन्ना विपुलमूलामलये सहस्रशरीरपतना सहस्राक्षे सहस्रपात् ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं ब्रह्मगिरिजन्य वर्णाश्रविधानी महापुण्यफलप्रदा ओं श्रीं श्रीं कमले कमलालये प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलाहरीं त्रीं सुन्दरी कृतमाता सकलानुहा शुक्तिसमुडमोत्तगा ओं श्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानन्दनिधना हरिब्रह्मेन्द्रसेविता ओं श्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं नारायणे नामरूपा नामरूपवर्चितारीङ्कारे विद्यायोपादेवचिता ओं श्रीं श्रीं कमले कमलालये प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं राजराजाक्षदारज्ञे रम्या रजोलोचना रञ्जनीरं नीरश्चारणतिङ्गलमेखला ओं श्रीं श्रीं कमले कमलालये प्रसीदा श्रीं श्रीं महालक्ष्मी नमो नमः ओं श्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलहरीं त्रीं प्रियारक्षाक्षाग्नि रमा रमणलमढा ओं श्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्ध्राय मम सर्व अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलहरीं त्रीं काम्या कमकलारूपा कदम्बकुसुमप्रिया कल्याणी जगदीकन्दा प्रणारसागर ओं श्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं कलावती कलालभाकान्ता कादम्बरीप्रिया वरदा वामनैना वारणीपदप्रा ओं श्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं धात्री विष्णुमाया विलासिनी विधा ओं विश्वादिकावेदिचाविचाजलवासिनी विधात्री विष्णुमाया विलासिनी स्वाहा ओं श्रीं श्रीं कमले कमलालये परसेद प्रसीदा श्रीं श्रीं महालक्ष्मी नमः ओं श्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्यधुरन्ध्राय मम अभीष्टमे प्रयच्छ स्वाहा ओं ऐं कैलरीं क्लीं सकलरीं सौः सकलरीं त्रीं क्षत्रस्वरूपा क्षत्रस्य क्षेत्रज्ञपालने जयवर्तिमणि मुक्ता क्षत्रमानसमक्षता स्वाहा ओं श्रीं श्रीं
कमले कमलालये प्रसीद प्रसीदात्रिं निंत्रिं महालक्ष्मी नमः ओम त्रिं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्य दुरंधराय मम अभीष्टमे प्रयुज्य स्वा ओम ऐं ऐलरीं क्रीं सकलरीं सौः सकलारीं त्रिं विद्यामलामञ्च वन्दारु जनवत्सला भगवादिनी वामकेशी विघ्नमण्डलवासिनी स्वा ओम त्रिं ह्रीं कमले कमलालये प्रसीद प्रसीदात्रिं निंत्रिं ओम महालक्ष्मी नमः ओम त्रिं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रमकार्य दुरंधराय मम अभीष्टमे प्रयुज्य स्वा ओम ऐं ऐलरीं क्लीं मासा कलड़िं सौः सकलड़िं त्रिमुक्तिमुक्तिमुक्तिकामसुभाषिनी समृताचक्षुषण्डा सदाचार प्रवर्तक ओम त्रिं त्रीं कमले कमलालये प्रसीद प्रसीदात्रिं निंत्रिं महालक्ष्मी नमः ओम त्रिं ह्रीं क्लीं ओम त्रीं ऐं ह्रीं वायुपुत्राय रमकार्य दुरंधराय मम अभीष्टमे प्रयुज्य स्वा ओम ऐं ऐलरीं क्लीं मासा कलड़िं सौः सकलारीं त्रीं तापत्रयाणि सदासमाक्लादिका तरुणी तापसारज्या धर्मज्यातमोपः ओम त्रिं त्रीं कमले कमलालये प्रसीद प्रसीदात्रिं निंत्रिं महालक्ष्मी नमः ओम त्रिं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यदुरंधराय मम अभीष्टमे देहि अभीष्टमे प्रयुज्य स्वा ओम ऐं ऐलरीं क्लीं कलड़िं सौः सकलड़िं त्रीं चित्तसत्त्वलक्षाणदाचिते कृतृमणि सत्त्वानि कृमुता ब्रह्माद्यानन्दजन्तिः ओम त्रिं त्रीं कमले कमलालये प्रसीद प्रसीदात्रिं निंत्रिं महालक्ष्मी नमो नमः ओम त्रिं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यदुरंधराय मम अभीष्टमे प्रयुज्य स्वा ओम ऐं ऐलरीं क्लीं सकलड़िं सौः सकलड़िं त्रीं परावृत्तिकृपावस्यन्ते प्रदेवतामध्यमावैकिरूपा भक्तवान् संस्का ओम त्रिं त्रीं कमले कमलालये प्रसीद प्रसीदात्रिं निंत्रिं महालक्ष्मी नमो नमः ओम त्रिं ह्रीं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यदुरंधराय मम अभीष्टमे प्रयुज्य स्वा ओम ऐं ऐलरीं क्लीं सकलड़िं सौः सकलानीं त्रीं कमेस्तरप्राणादिकृतज्ञा कम्बुषदा शृङ्गारसम्पूर्णा जया जलान्धरसदा ओम त्रिं त्रीं कमले कमलालये प्रसीद प्रसीदात्रिं निंत्रिं महालक्ष्मी नमः ओम त्रिं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यदुरंधराय मम अभीष्टमे प्रयुज्य स्वा ओम ऐं ऐलरीं क्लीं सकलड़िं सौः सकलानीं त्रीं ऊर्जाणविल्य बिन्दुमण्डलवासिनी रोहयक्रमारज्जारहस्तर्पणत्रिपदा ओम त्रिं त्रीं कमले कमलालये प्रसीद प्रसीदात्रिं निंत्रिं महालक्ष्मी नमः ओम त्रिं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यदुरंधराय मम अभीष्टमे प्रयुज्य स्वा ओम ऐं ऐलरीं क्लीं सकलड़िं सौः सकलड़िं त्रीं सत्यप्रसादिनी विश्वाक्षिणी षट्भुजाक्षणं देवतायुक्ता षट्पुण्यभरपूर्ता ओम त्रिं त्रीं कमले कमलालये प्रसीद प्रसीदात्रिं निंत्रिं महालक्ष्मी नमो नमः ओम त्रिं क्लीं श्रीं ऐं ह्रीं वायुपुत्राय रामकार्यदुरंधराय मम अभीष्टमे प्रयुज्य स्वा ओम ऐं ऐलरीं क्लीं सकलड़िं सौः सकलड़िं त्रीं जड़े
सर्व व्याधि प्रशमनी सर्व भूत निवारणी
श्री षोडशाक्षरी
क्लीं श्रीं ऐं क्लीं वायुपुत्राय रामकाय रुद्राय मम विष्णुवे प्रेत्य स्वाहा ओम क्लीं क्लीं वासकर्णो सकलानि श्रीं नमः परमात्मे के भौते ब्रह्मे कमे प्रमाण विद्या ओम क्लीं कामले कमलाय प्रसिद्धात् मंत्र भागते ओम क्लीं श्रीं ऐं क्लीं वायुपुत्राय रामकाय रुद्राय मम विष्णुवे प्रेत्य स्वाहा ओम क्लीं क्लीं वासकर्णो सकलानि श्रीं वाचा भगवते नमः सुखाय क्लीं नमः ओम क्लीं कामले कमलाय प्रसिद्धात् मंत्र भागते
Gamale, Kamala, Yep, Zero, Zero,
कमले कमलाय प्रसीद महालक्ष्मी नमो नमः ओम श्रीं क्लीं श्रीं ऐं क्लीं वैकुंठाय रमकाय मम अभीष्टमे प्रिय स्वभावं मे हरिं क्लीं सर्वं सकल कृपाकर्त्री तत्त्वं समकार्यं सदा सर्वकुटुम्बे ओम श्रीं क्लीं कमलाय प्रसीद ओम महालक्ष्मी ओम श्रीं क्लीं श्रीं ऐं क्लीं वैकुंठाय रामकाय ब्रह्मराय विष्णुमे प्रिय स्वभावं मे हरिं क्लीं सकल कमले कमलाय प्रसीद महालक्ष्मी श्री ऐं वायुपुत्राय रमकाय विष्णुमे स्वभावं मे हरिं क्लीं सकल
महालक्ष्मी नमो नमः ओम श्रीं क्लीं श्रीं क्लीं ह्रीं क्लीं स्वाहा रामकार्य गुरुद्राय महेश्वरी स्वाहा ओम श्रीं श्रीं कमले कमलाय प्रसीद प्रसीदात्रिं नित्रिं महालक्ष्मी नमः ओम श्रीं क्लीं क्लीं वायुपुत्राय रामकार्य गुरुद्राय महेश्वरी स्वाहा ओम श्रीं श्रीं कमले कमलाय प्रसीद प्रसीदात्रिं नित्रिं महालक्ष्मी नमो नमः श्रीं क्लीं ह्रीं वायुपुत्राय रामकार्य गुरुद्राय महेश्वरी स्वाहा ओम श्रीं श्रीं कमले कमलाय प्रयच्छ स्वाहा ओम श्रीं श्रीं कमले कमलाय प्रसीद प्रसीदात्रिं नित्रिं महालक्ष्मी नमो नमः ओम श्रीं क्लीं ह्रीं वायुपुत्राय रामकार्य गुरुद्राय महेश्वरी स्वाहा ओम श्रीं श्रीं कमले कमलाय प्रसीद प्रसीदात्रिं नित्रिं महालक्ष्मी नमो नमः ओम श्रीं क्लीं ह्रीं वायुपुत्राय रामकार्य गुरुद्राय मम अभीष्टमे प्रयच्छ स्वाहा ओम ओम वनस्पतिर्वये दिव्ये नारायणे स्मृतः अग्रे सर्वदेवानां धूपोऽयं पृथ्वीधां धूपमाग्रापयामि वनस्पतिर्वये दिव्ये गणपति ओम धो वनस्पतिर्वये दिव्ये नारायणे स्मृतः अग्रे सर्वदेवानां धूपोऽयं पृथ्वीधां धूपमाग्रापयामि साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीं समर्पयामि ओम भूर्भुवः स्वाहा रामप्रियाय हनुमते वातात्मजाय यथा दीपयति दीपं तथा मम कार्यं प्रदीपया साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीं समर्पयामि ओम भूर्भुवः स्वाहा समुद्रवड़ेन्मर्गो देवश्चिमेः उदयो योनः प्रचोदयात् सत्यं दत्तेन वज्ञामृतमस्तोमृतोपसरणसे आवाहित सर्वाभ्यो देवताभ्यो नमः आवाहित सर्वाभ्यो देव्यो नमः अवसरार्धमृतनारिकेलकण्ठैरावृत ओम प्रणय स्वाहा ओम अपानाय स्वाहा ओम दानाय स्वाहं यानाय स्वाहं समानाय स्वाहा संसरतत्मात्मने ताम्बूलादि सर्वोपचारां समर्पयामि आरति मंगलं कौसलेन्द्राय महनीय गुणात्मने मंगलं कौसलेन्द्राय महनीय गुणात्मने नीराजनं समर्पयामि नीराजनानन्तरं शुद्धाचमनीं समर्पयामि नमः पार्वतीपतये अकडे बेटी आनन्दकर्पूर नीराजनानन्तरं शुद्धाचमनीं समर्पयामि नमः पार्वतीपतये हर हर महादेव शम्भो शङ्कर अनन्तरं शुद्धाचमनीं समर्पयामि नीराजनानन्तरं शुद्धाचमनीं समर्पयामि ओम श्रीं ह्रीं क्लीं ख्यात श्रीरामदूतः पवनत्रविङ्गाट्टः सीता सुखावर्ता दशमुख विजयलक्ष्मण प्राणदाता अनिता जोषदात्रेलक्षतोयो वीरश्रीमान् हनुमान् मम सर्वदिशितं कार्यसिद्धिं दद्यात् इति हृदयाञ्जलिनमस्कारं समर्पयामि प्रदक्षिणनमस्कारं समर्पयामि साष्टाङ्ग प्रदक्षिणनमस्कारं समर्पयामि छत्रमाच्छादयामि जमनीगलं समर्पयामि नित्यं दर्शयामि गीतं श्रावयामि आन्दोलितानारोहयामि गजारोहमवाहिमि समस्तराजोपचार देहोपचार शिक्षोपचार भक्त्योपचार पूजां समर्पयामि नेस्य स्मृत्या जनामोच्चाद पूजा क्रियादिशोन्योन संपूर्णामिति सच्योन्तमचितं मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी जनार्दना जनार्दने यत्पूजितं मया देवा परिपूर्णं तदस्यनिया ध्यानावाहनादि षोडशोपचार पूजान् भगवान् सर्वात्मकः भगवती सर्वात्मकः यतोक्तं श्रीमन्त्राधिष्ठानदेवतार्पणमस्तु मंत्राधिष्ठानदेवी अर्पणमस्तु।